तत्त्वज्ञ सर्वलोकोपकारका वयं चातिथयः प्राप्ता आतिथेयोऽसि सुव्रता ज्ञानदानेन संसार सागरात् तारयस्व नः कलौ कलुषचित्ताये नरः पापरताः सदा केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनात् इष्टसिद्धिकरं पुण्यं दुःखदारिद्र्यनाशनं सर्वरोगहरं स्तोत्रं सूतनो वक्तुमर्हसि। श्रीसूत उवाच शृणुध्वं ऋषयः सर्वे नैमिषारण्यवासिनः तत्त्वज्ञानतपोनिष्ठाः सर्वशास्त्रविशारदाः स्वयंभुवा पुरा प्रोक्तं नारदाय महात्मने तदहं सम्प्रवक्ष्यामि श्रोतुं कौतूहलं यदि। ऋषयवोचुः किमाह भगवान् ब्रह्मा नारदाय महात्मने सूतपुत्र महाभाग वक्तुमर्हसि साम्प्रतम्। श्रीसूत उवाच दिव्यसिंहासनासीनं सर्वदेवैरभिष्टुतं साष्टाङ्गं प्रणिपत्यैनं ब्रह्माण्डं भुवनेश्वरं नारदः परिपप्रच्छ कृताञ्जलिरुपस्थितः। नारद उवाच लोकनाथ सुरश्रेष्ठ सर्वज्ञा करुणाकरा षण्मुखस्य परं स्तोत्रं पावनं पापनाशनं हे धातः पुत्रवात्सल्यात् तत्त्वदा प्रणताय मे उपदिश्यतु मामेवं रक्ष रक्ष कृपानिधे। ब्रह्मोवाच शृणु वक्ष्यामि देवर्षे स्तवराजमिदं परं मातृकामालिकायुक्तं ज्ञानमोक्ष सुखप्रदं सहस्राणि च नामानि षण्मुखस्य महात्मनः यानि नामानि दिव्यानि दुःखरोगहराणि च तानि नामानि वक्ष्यामि कृपया त्वयि नारद। जपमात्रेण सिद्ध्यन्ति मनसा चिन्तितान्यपि इहामुत्र परं भोगं लभते नात्र संशयः। इदं स्तोत्रं परं पुण्यं कोटियज्ञफलप्रदं संदेहो नात्र कर्तव्यः शृणु मे निश्चितं वचः। अस्य श्री सुब्रह्मण्य सहस्रनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता सरजन्माक्षय इति बीजम् शक्तिधरोक्षय कार्तिकेय इति शक्तिः क्रौञ्चधर इति कीलकम् शिखिवाहन इति कवचम् षण्मुखाय इति ध्यानम् श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् ध्यायेत् षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितं बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितं कर्णालम्बितकुण्डलप्रविलसद्गण्डस्थलाशोभितं काञ्चीकङ्कणकिङ्किणीरवयुतं शृङ्गारसारोदयं
ध्याये दीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गुहं खेटं कुक्कुटमङ्कुशं च वरदं पासं धनुश्चक्रकम् वज्रं शक्तिमसिं च शूलमभयं दोर्भिधृतं षण्मुखम् देवं चित्रमयूरवाहनगतं चित्राम्बरालङ्कृतम् स्तोत्रम् अचिन्त्यशक्तिरनघा स्वक्षोभ्यस्त्वपराजितः अनाथवत्सलो मोघ स्वशोकोऽप्यजरो भयः अत्युदारो ह्यघहरा स्वग्रगण्यो द्विजासुतः अनन्तमहिमापारो नन्तसौख्यप्रदो व्ययः अनन्तमोक्षदो नादि रप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्र धुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाधार स्त्वनिमादिगुणोऽग्रणीः अचञ्चलोऽमरस्तुत्यो ह्यकलङ्कोऽमितासनः अग्निभूरनवद्याङ्गो यद्भूतोऽभीष्टदायकः अतीन्द्रियो प्रमेयात्मा यदृश्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्य आढ्य आगमसंस्तुतः आर्तसंरक्षणस्त्वाद्य आनन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरदा आनन्द्यार्थफलप्रदः आश्चर्यरूप आनन्द आपन्नार्तिविनाशनः इभवक्त्रानुजस्त्विष्ट इभासुरहरात्मजः इतिहासश्रुतिस्तुत्या इन्द्रभोगफलप्रदः इष्टापूर्तफलप्राप्ति रिष्टेष्टवरदायकः इहामुत्रेष्टफलदा इष्टदस्त्विन्द्रवन्दितः ईडनीयस्त्वी सपुत्रा ईप्सितार्थप्रदायकः इति भीतिहरश्चेड्या ईषण्णात्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साह उदारश्चोत्सवप्रियः उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्त उग्रशमन उद्वेगघ्नोरगेश्वरः उरुप्रभावश्चोदीर्ण उमापुत्र उदारधीः ऊर्ध्वरेताः सुतस्तूर्ध्व गतिदस्तूर्जपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः ऊर्जावानूर्जितोदार ऊर्जितोर्जितशासनः ऋषिदेवगणस्तुत्या ऋणत्रयविमोचनः ऋजुरूपो ऋजुकर ऋजुमार्गप्रदर्शनः ऋतंभरो ऋजुप्रीता ऋषभस्तृद्धिदस्तृतः लुलितोद्धारको लूत भवपासप्रभञ्जनः येनाङ्कधर सत्पुत्र एकयेनो विनाशनः ऐश्वर्यदश्चैन्द्रभोगी चैतिह्यश्चैन्द्रवन्दितः ओजस्वी चौषधिस्थान मोजोदश्चौदनप्रदः औदार्यशील औमेय औग्र औन्नत्यदायकः औदार्य औषधकर औषधं चौषधाकरः अंशुमानं सुमालीड्य
अम्बिकातनयो नदः अन्धकारी सुतोऽन्धत्वा हारी चाम्बुजलोचनः अस्तमायो मराधीसो यस्पष्टोस्तोकपुण्यदः अस्तामित्रोस्तरूपश्च खलस्तु गतिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चधारणः कामदः कारणं काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः कीर्तिकृत्कुट्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कुशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत् कामरूपः कल्पतरुः कान्तः कामितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः कलुषघ्नुः क्रियाशक्तिः कठोरः कवचीकृति कोमलाङ्गः कुशप्रीतः कुत्सितघ्नः कलाधरः ख्यातः खेटधरः खड्गी खट्वाङ्गी खलनिग्रहः ख्यातिप्रदः खेचरेशः ख्यातेः खेचरस्तुतः खरतापहरः स्वस्थः खेचरः खेचराश्रयः खण्डेन्दुमौलितनयः खेलः केचरपालकः खस्थलः खण्डितार्कश्च खेचरी जनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः गतिप्रदो गुणनिधिः गम्भीरो गिरिजात्मजः गूढरूपो गदहरो गुणाधीशो गुणाग्रणीः गोधरो गहनो गुप्तो गर्वघ्नो गुणवर्धनः गुह्यो गुणज्ञो गीतज्ञो गतातङ्को गुणाश्रयः गद्यपद्यप्रियो गण्यो गोस्तुतो गगनेचरः गणनीयचरित्रश्च गतक्लेशो गुणार्णवः घूर्णिताक्षो घृणिनिधिः घनगम्भीरघोषणः घण्टानादप्रियो घोषो घोरघौघविनाशनः घनानन्दो घर्महन्ता घृणावान् घृष्टिपातकः घृणीघृणाकरो घोरो घोरदैत्यप्रहारकः घटितैश्वर्यसन्दोः घनार्धो घनसङ्क्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्च फलद्युतिः चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः चित्रकेलिश्चित्रतर चिन्तनीयश्च मत्कृतिः चोरघ्नश्चतुरश्चारु चामीकरविभूषणः चन्द्रार्ककोटिसदृश चन्द्रमौलितनूभवः छादिताङ्गश्च महन्ता छेदिताखिलपातकः छेदीकृततमः क्लेश छत्रीकृतमहायसाः छादिताशेषसन्तापा स्फुरितामृतसागरः छन्नत्रैगुण्यरूपश्च छातेहश्चिन्नसंशयः छन्दोमयश्छन्दगामी छिन्नपाशश्च विच्छदः जगद्धितो जगत्पूज्यो जगज्येष्ठो जगन्मयः जनको जाह्नवीसूनुर्जितामित्रो जगद्गुरुः जयी जितेन्द्रिय
निर्जयो जैत्रो जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाड्यापहारकः जपाकुसुमसङ्कासो जनलोचनशोभनः जनेश्वरो जितक्रोधो जनजन्म निबर्हणः जयदो जन्तुतापघ्नो जितदैत्य महाव्रजः जितमायो जितक्रोधो जितसङ्गो जनप्रियः झञ्झानिलमहावेगो झरिताशेषपातकः झर्झरीकृतदैत्यौघो झल्लरीवाद्यसम्प्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्कारनृत्तविभवः टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्च टङ्कितैनस्तमोरविः डम्बरप्रभवो डम्भो डम्बो डमरुकप्रियः डमरोत्कटसन्नादो डिम्भरूपस्वरूपकः दक्खानादप्रीतिकरो ढालितासुरसङ्कुलः ढौकितामरसन्दोः ढुण्डिविघ्नेश्वरानुजः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः त्रयीमयि स्त्रिकालज्ञ स्त्रिमूर्ति स्त्रिगुणात्मकः त्रिदशेषस्तारकारी स्थापघ्नस्तापसप्रियः तुष्टिदस्तुष्टिकृत्तीक्ष्ण स्तपोरूपस्त्रिकालवित् स्तोतास्तव्यस्तवप्रीतः स्तुतिस्तोत्रं स्तुतिप्रियः स्थितस्थायी स्थापकश्च स्थूलः सूक्ष्मप्रदर्शकः स्थविष्टः स्थविरः स्थूलः स्थानदस्थैर्यदः स्थिरः दान्तोदयापरो दाता दुरितघ्नो दुरासदः दर्शनीयो दयासारो देवदेवो दयानिधिः दुरादर्शो दुर्विगाह्यो दक्षो दर्पणशोभितः दुर्धरो दानशीलश्च द्वादशाक्षो द्विषड्भुजः द्विषट्कर्णो द्विषड्बाहुर्दीनसन्तापनाशनः दण्डसूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः दीर्घवृत्तो दीर्घबाहुर्दीर्घदृष्टिर्दिवस्पतिः दण्डो दमयिता दर्पो देवसिंहो दृढव्रतः दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्ष्यो दिव्यमण्डनः दुरोदरघ्नो दुःखघ्नो दुरारिघ्नो दिशाम्पतिः दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः दम्भो दृप्तश्च देवर्षि दैवज्ञो दैवचिन्तकः धुरन्धरो धर्मपरो धनदो धृतिवर्धनः धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः धनाध्यक्षो धनपतिर्धृतिमान् धूतकल्बिषः धर्महेतुर्धर्मसूरो धर्मकृद्धर्मविद्ध्रुवः धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः निरवध्यो निराधारो निष्कलङ्को निरञ्जनः
निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः निरवद्यो निरीहश्च निर्दर्शो निर्मलात्मकः नित्यानन्दो निर्जरेशो निःसङ्गो निगमस्तुतः निष्कण्टको निरालम्बो निष्प्रत्यूहो निरुद्भवः नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः नेता निधिर्नैकरूपो निराकारो नदीसुतः पुलिन्दकन्यारमणः पुरुजित्परमप्रियः प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः पुण्याकारः पुण्यरूपः पुण्यः पुण्यपरायणः पुण्योदयः परं ज्योतिः पुण्यकृत् पुण्यवर्धनः परानन्दः परतरः पुण्यकीर्तिः पुरातनः प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः पूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः प्रसन्नः परमस्पष्टः परः परिबृढः परः परमात्मा परब्रह्मा परार्धः प्रियदर्शनः पवित्रः पुष्टिदः पूर्तिः पिङ्गळः पुष्टिवर्धनः पापहारी पासधरः प्रमत्तासुरशिक्षकः पावनः पावकः पूज्यः पूर्णानन्दः परात्परः पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः प्राणदः प्राणिजनकः प्रदिष्टः पावकोद्भवः परब्रह्मस्वरूपश्च परमैश्वर्यकारणम् परर्दिदः पुष्टिकरः प्रकाशात्मा प्रतापवान् प्रज्ञापरः प्रकृष्टार्थः पृथुपराक्रमः फणीश्वरः फणिवरः फणामणिविभूषणः फलदः फलहस्तश्च फुल्लाम्बुजविलोचनः फडुच्छाटितपापौघः फणिलोकविभूषणः बाहुलेयो बृहद्रूपो बलिष्ठो बलवान् बली ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमतां वरः बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः बृहद्भानुतनूद्भूतो बृहत्सेनो बिलेशयः बहुबाहुर्बलश्रीमान् बहुदैत्यविनाशकः बिलद्वारान्तरालस्थो बृहच्छक्ति धनुर्धरः बालार्कद्युतिमान् बालो बृहद्वक्षा बृहद्धनुः भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः भवतापप्रशमनो भोगवान् भूत
सर्वभावनः भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः भूरिभोगप्रदो भद्रो भजनीयोऽभिषग्वरः महासेनो महोदारो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महोत्साहो महाबलः महाभोगी महामायी मेधावी मेखली महान् मुनिस्तुतो महामान्यो महानन्दो महायशाः महोर्जितो माननिधिर् मनोरथफलप्रदः महोदयो महापुण्यो महाबलपराक्रमः मानदो मतिदो माली मुक्तामाला विभूषणः मनोहरो महामुख्यो महर्धिर्मूर्तिमान् मुनिः महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः मुदाकरो मुक्तिदाता महाभोगो महोरगः यशस्करो योगयोनिर् योगिष्ठो यमिनाम्बरः यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी यतिसेव्यो योगयुक्तो योगविद्योगसिद्धिदः यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः यातनारहितो योगी योगी सो योगिनाम्बरः रमणीयो रम्यरूपो रसज्ञो रसभावनः रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः रणप्रियो रणोदारो रागद्वेषविनाशनः रत्नार्चिरुचिरो रम्यो रूपलावण्यविग्रहः रत्नाङ्गदधरो रत्नभूषणो रमणीयकः रुचिकृद्रो च मानश्च रञ्जितो रोगनाशनः राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः राजद्वेदागमस्तुत्यो रजः सत्त्वगुणान्वितः रजनीसकलारम्यो रत्नकुण्डलमण्डितः रत्नसन्मौलिसौभाढ्यो रणन्मञ्जीरभूषणः लोकैकनाथो लोकेशो ललितो लोकनायकः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकबन्धुर्लोकधाता लोकत्रयमहाहितः लोकचूडामणिर्लोक वन्द्यो लावण्यविग्रहः लोकाध्यक्षस्तु लीलावान् लोकोत्तरगुणान्वितः वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः विबुधाग्रचरो वस्यो विकल्प परिवर्जितः विपासो विगतातङ्को विचित्राङ्गो विरोचनः विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः वचस्करो व्यापकश्च विज्ञानी विनयान्वितः विद्वत्तमो विरोधिघ्नो वीरो विगतरागवान् वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित् विश्वकर्मा वीतभयो वागीशो वासवार्चितः वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वरासनः विशाखो विमलो वाग्मी
वेदधरो वटुः वीरचूडामणिर्वीरो विद्येसो विबुधाश्रयः विजयी विनयी वेत्ता वरीयान् विरजावसुः वीरघ्नो विज्वरो वेद्यो वेगवान् वीर्यवान् वसी वरशीलो वरगुणो विशोको वज्रधारकः सरजन्माशक्तिधरः शत्रुघ्नुः शिखिवाहनः श्रीमान् शिष्टिः शुचिः शुद्धः शाश्वतः श्रुतिसागरः शरण्यः शुभदः शर्मा शिष्टेष्टः शुभलक्षणः शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः सितिकण्ठात्मजः सूरः शान्तिदः शोकनाशनः षण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः षट्चक्रस्थः षडूर्मिघ्नुः षडङ्ग श्रुतिपारगः षड्भावरहितः षट्कः षट्शास्त्रस्मृतिपारगः षड्वर्गदाता षड्ग्रीवः षडरिघ्नः षडाश्रयः षट्किरीटधरः श्रीमान् षडाधारश्च षट्क्रमः षट्कोणमध्यनिलयः षण्डत्वपरिहारकः सेनानी सुभगः स्कन्दः सुरानन्दः सतां गतिः सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वदः सुखी सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धसाधुः सुरेश्वरः सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः सुधापतिः स्वयं ज्योतिः स्वयंभूः सर्वतोमुखः समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुहृत् सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्यसाधकः सम्भाव्यः सुमनः सेव्यः सकलागमपारगः सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः सर्वदेवमयः सत्यः सदा मृष्टान्नदायकः सुधापी सुमतिः सत्यः सर्वविघ्नविनाशनः सर्वदुःखप्रशमनः सुकुमारः सुलोचनः सुग्रीवः सुधृतिः सारः सुराराध्यः सुविक्रमः सुरारिघ्नः स्वर्णवर्णः सर्पराजः सदा शुचिः सप्तार्चिद्भूसुरवरः सर्वायुधविशारदः हस्तिचर्माम्बरसुतो हस्तिवाहनसेवितः हस्तचित्रायुधधरो हृताघो हसिताननः हेमभूषो हरिद्वर्णो हृष्टिदो हृष्टिवर्धनः हेमाद्रिभिद्धं स्वरूपो हुङ्कार हतकल्बिषः हिमाद्रिजाता तनुजो हरिकेशो हिरण्मयः हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः हिरण्यवर्णो हितकृद्धर्षदो हेमभूषणः हरप्रियो हितकरो हतपापो हरोद्भवः क्षेमदः क्षेमकृत्क्षेम्यः क्षेत्रज्ञः क्षामवर्जितः क्षेत्रपालः क्षमाधारः क्षेमक्षेत्रः क्षमाकरः क्षुद्रघ्नः क्षान्तिदः क्षेमः क्षितिभूषः क्षमाश्रयः
क्षालितागः क्षितिधरः क्षीणसंरक्षणक्षमः क्षणभङ्गुरसन्नद्धा घनशोभिकपर्दकः क्षितिभृन्नाथतनया मुखपङ्कजभास्करः क्षताहितः क्षरः क्षन्ता क्षतदोषः क्षमानिधिः क्षपिताखिलसन्तापः क्षपानाथः समाननः इति नाम्नां सहस्राणि षण्मुखस्य च नारदा यः पठेत् शृणुयाद्वापि भक्तियुक्तेन चेतसा स सद्यो मुच्यते पापैर्मनोवाक्काय सम्भवः आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यविवर्धनम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वात्मना ब्रह्मन् नियमेन जपेत् सुधीः इति स्कन्दपुराणे ईश्वरप्रोक्ते ब्रह्मनारदसंवादे श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम् सम्पूर्णम्। श्री आञ्जनेय सहस्रनामस्तोत्रम्। हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नयोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनधो निर्गुणाकारो वीरो निधिपतेर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादि भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वज्येष्ठो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वृद्धो युवा तत्त्वगम्यः सखायजः अञ्जनासूनुरव्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवस्वर्महर्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्ठः फल्गुनप्रियः गोष्पदीकृतवारीशः पूर्णकामोधरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अक्षघ्नो रामदूतश्च शाकिनी जीविताहरः बभूकारः हतारातिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः
श्रीशो जनेश्वरः जगत्सृतो हरे श्रीशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्रः सितपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्नतिः सद्गतिर्भुक्ति मुक्तिदः कीर्तिदायकः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वालिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रीभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जनः कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः विश्वभोक्ताथमारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलाहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्ते पुण्यगीते जगत्पावन पावनः देवेशोमितरोमाथ रामभक्ताविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः कपिलः कपिशः पुण्यराते द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्यायी हृषीकेशो विष्णुभक्तो जटीबली देवारिदत्महाहोता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी घनशोकोत्थतापहत्तापराशरः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबद्धो यातु धानरिपुप्रियः छायापहारे भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वर क्रोधः क्रोधसंरक्तलोचनः क्रोधहत्ता तापहत्ता भक्ताभयवरप्रदः भक्तानुकम्पे विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान् यमो निरृतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविः
रविश्चन्द्रकुजः सौम्यो गुरुः काव्यशनैश्चरः राहुः केतुर्मरुद्धाता धाता हत्ता समीरजः मशकीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधाः विकव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो मधुरो मितविक्रमः उत्तीर्णोत्तीर्णगतिमान् सद्गति पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो यनन्तरः विपाप्मा निष्कलङ्कोऽथ महान् महदहं कृतिः खं वायुः पृथिवी चापो वह्निर्दिक्काल एकलः क्षेत्रज्ञक्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भोजरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उत्कीथो वेदाङ्गो वेदपारगः प्रतिग्रामस्थितः सत्यः स्फूर्तिदाता गुणाकरः नक्षत्रमालीभूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् सर्वरीपतिः कल्किलारावसन्त्रस्त भूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरस्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म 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 पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहत्यशाः बृहद्धनु बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहत्बाहुर्बृहत्तनुः बृहत्कलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहत्गते बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्ते बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तरासास्थितः श्रीशो दिव्यौषधीवशखगः शाखामृगः कपीन्द्रोऽथ पुराणः प्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितारातिः सदानन्ददयीसिता गोपालो गोपतिर्योद्धा कलिस्फालपरात्परः मनोवेगी सदा योगी संसारभयनाशनः
सुखं सुखप्रदो नागो महेशकृतसंस्तवः माहेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुश्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिंकारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठश्च वनो नारदस्तुम्बुरुर्हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्रा मन्त्रो मन्त्रयितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माताथ मारुतिः सहस्रमूर्धा सहस्रास्यः सहस्राक्षः सहस्रपात् कामजित् कामदहनः कामः काम्यफलप्रदः मूत्रोपहारे रक्षोघ्नः क्षितिभाराहरो बलः नखद्दं श्रायुधो विष्णु भक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभर्गो महित्थिदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महासमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभकृतागमः अम्भोधिलङ्घनसिद्धः सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पसिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातॄनिषेवितः सप्तलोकैकमकुटः सप्तहोत्रस्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः सप्तच्छन्दोनिधिः सप्तछन्दः सप्तजनाश्रयः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भ दोषः पुत्रपौत्रदः प्रतिवादी मुखस्तम्भो हृष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथ महेश्वरः मेखले कवचे खड्गे भ्राजिष्णुजिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहसातनः बालग्रहविनाशी च धर्मनेता कृपाकरः
शतक्रतुः शतमन्युस्तुतस्तुत्यः स्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मेघवृष्टिश्चाभीष्टदो निष्टनाशनः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थे धन्यो सुराराति पुण्डरीकाक्षात्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशे सुरेश्वरः अचलोद्धारको नित्यः सेतुकृत्रामसारथिः आनन्द परमानन्दो मत्स्य कूर्मो निधिशयः वराहो नारसिंहश्च वामनो जमदग्निजः रामकृष्णशिवो बुद्धः कल्की रामाश्रयो हरिः नन्दे भृङ्गे च चण्डे च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयोद्धाविशारदः कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः क्लीक्लीरावहताराति गर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः स्वस्थस्त्वस्वास्थ्यः दुःख सातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठस्थितिकण्ठश्च सहायः सहनायकः अस्थूलस्त्वलनुर्भर्गो देवसंश्रुतिनाशनः अध्यात्मवेद्यासारश्चाप्यध्यात्मकुशलः सुधेः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्ठः कुण्डलीचित्रमाली योगविदाम्बरः विपश्चित् कविरानन्द विग्रहो नल्
सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भवेष्णुरोजिष्णुग्रसिष्णुस्थाणुरेव च हरेरुद्रानुकृद्वृक्षकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी कृतपूर्णकपालभृत् अनुकूलोऽक्षयोपायो न पायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्र्यक्ष प्रभुदृढः अष्टाङ्गयोगफलभोः सत्यसन्धः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतवित्रावणक्षमः पञ्चाक्षरः परपञ्चमातृको रञ्जनोध्वजः योगिनी वृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुत्रुतदण्डोदशात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धप्रमोद आनन्दः सप्तजिह्वपतिधरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वर्लोकभयहृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नीता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दीप्रियस्वतन्त्रश्च मेखलीडमरुप्रियः लोहिताङ्गः समित्वग्निः षड्ऋतुः सर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोद्धतः पञ्चविंशतितत्त्वज्ञ स्थारको ब्रह्मतत्परः त्रिमार्गवसतेर्भीमः सर्वदुष्टनिबर्हणः ऊर्जस्वामी जलस्वामी शूलीमालिनिशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनीडाकिनी यक्षरक्षो भूतप्रभञ्जनः सत्यो जातः कामगते ज्ञानमूर्तेर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्णवति मन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभूरुग्रश्च कामधुः सदा गतिर्मातरिष्पारामपादाब्जः षट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च
कथं तस्य भवत्येव न संशयः। राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यन्ते च त्रिपक्षतः। अश्वत्थमूले जपतां नास्ति वैरिकृतं भयम्। त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता। ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः ऐहिकामुष्मिकान् सोऽपि लभते नात्र संशयः। सङ्ग्रामे सन्निविष्टानां वैरिवित्रावणं भवेत्। जरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां। य इदं पठते नित्यं पाठयेत् वा समाहितः।